श्री वाराह्यनुग्रहाष्टकम् ईश्वर उवाच मातर्जगद्र चरनाटक सूत्रधारः त्वद्रूपमा कलयुतुं परमार्थतोयम् ईशोऽप्यमीश्वर पदं समुपैति तादृक् कोऽन्यस्तवं किमिव तावक मा दधातु नामानि किन्तु गृणतस्तव लोकतुण्डे नाडम्बरं स्पृशति दण्डधरस्य दण्डः यल्लेश लम्बित भवाम्भुनिधिर्यतोय त्वन्नाम संस्कृतिरियं ननु न स्तुतिस्ते त्वच्चिन्तनादर समुल्ल सदप्रमेय आनन्दो दया समुदितः स्फुटरो महर्षः मातर्नमामि सुदिनानि सदेत्यमुं त्वाम् अभ्यर्थयेर्धमिति पूरयताद्धयालो इन्द्रेन्दुमौलि विधि केशव मौलिरत्न रोचिश्च योज्वलित पाद सरोज युग्मे चेतो नतो मम सदा प्रतिबिम्बिता त्वम् भूया भवानि भवनाशिनि भावये त्वाम् लीलोद्रुतक्षितितलस्य वराहमूर्तेः वाराहमूर्तिरखिलार्धकरी त्वमेय प्रालेय रश्मिषु कल्लोलसितावतंस त्वं देवी वामतनुभाग हराहरस्य त्वामम्ब तप्तकनकोज्ज्वल कान्तिमन्तः ये चिन्तयन्ति युवती तनुमागलान्तम् चक्रायुधां त्रिनयनां वरपोतृवक्त्रां तेषां पदाम्भुजयुगं प्रणमन्ति देवाः त्वत्सेवनस्खलितपापचयस्य मातः मोक्षोऽपि यस्य न सतो गणनामुपैति देवासुरो रगनृपूचितपादपीठः कस्याश्रियः खलु भाजनतां न धत्ते किं दुष्करं त्वयि मनोविषयं गतायां किं दुर्लभं त्वयि विधानु वदर्चितायां किं दुर्भरं त्वयि सकृत् स्मृतिमागतायां किं दुर्जयं त्वयि कृत स्तुतिवादपुंसाम् इति श्री वाराह्यनुग्रहाष्टकं संपूर्णम्।